निशमय्य तव अद तवाद यानवार्तां भृशम् आर्ताः भृशमार्ता पशुपालबालिकाः ताः पशुपालबालिकास्ता। किम् इदं किम् इदं किमिदं किमिदं कथं नु इति इमा न्वितीमा नु इति इमाः समवेदाः समवेदा परिदेवितानि अकुर्वन् परिदेवितान्यकुर्वन्। निशमय्य तवादयानवार्तां भृशमार्ता पशुपालबालिकास्ता। किमिदं किमिदं कथं न्वितीमा समवेदा परिदेवितान्यकुर्वन्। करुणानिधिः एषा करुणानिधिरेष नन्दसूनुः नन्दसूनु कथम् अस्मान् कथमस्मान् विसृजेद् अनन्यनादाः विसृजेदनन्यनादा बद नः किमु दैवम् एवम् आसीद् इति दैवमेवमासीदिति ताः त्वद् गतमानसा विलेभुः तास्त्वद्गतमानसा विलेभो। करुणानिधिरेष नन्दसूनु कथमस्मान् विसृजेदनन्यनादा बदनः किमु दैवमेवमासीदिति तास्त्वद्गतमानसा विलेभु। चरमप्रहरे प्रतिष्ठमानः प्रतिष्ठमाना सह पित्रा निजमित्रमण्डलैः च निजमित्रमण्डलैश्च परितापभरं निदम्बिनीनां शमयिष्यन् व्यमुजः व्यमुज सगायम् एकं सगायमेकम्। चरमप्रहरे प्रतिष्ठमाना सह पित्रा निजमित्रमण्डलैश्च परितापभरं निदम्बिनीनां शमयिष्यन् व्यमुजः सगायमेकम्। अचिराद् उपयामि अचिरादुपयामि सन्निधिं वह वो भविता साधु मया एव मयैव सङ्गमश्रीः सङ्गमश्री अमृताम्बुनिधौ निमज्जयिष्ये द्रुतम् इति आश्वसिता द्रुतमित्याश्वसिता वधूः अकार्षीः वधूरकार्षी। अचिरादुपयामि सन्निधिं वो भविता साधु मयैव सङ्गमश्री अमृताम्बुनिधौ निमज्जयिष्ये द्रुतमित्याश्वसिता वधूरकार्षी। सविषादपरं सयाञ्चम् उच्चैः अधिदूरं सयाञ्चमुच्चैरधिदूरं वनिताभिः ईक्ष्यमाणः वनिताभिरीक्ष्यमाणा मृदु तद्दिशि पादयन् अपाङ्गान् पादयन्नपाङ्गान् सबलः अक्रूररथेन सबलो अक्रूररथेन निर्गतः अभूः निर्गतो अभू। सविषादभरं सयाञ्जमुच्चैरधिदूरं वनिताभिरीक्ष्यमाणा। मृदु तद्दिशि पादयन्नभाङ्गान् सबलो अक्रूररथेन निर्गतो भूः। अनसा बहुलेन वल्लवानां मनसा च अनुगतः अद मनसा चानुगतोद वल्लभानां मनसा च अनुगतः अद वल्लभानां वनम् आर्तमृगं वनमार्तमृगं विषण्णवृक्षं समदीदतः सम अदीदः यमुनातडीम् अयासीः यमुनातडीमयासी। अनसा बहुलेन वल्लवानां मनसा चानुगतोऽधवल्लभानां वनमार्तमृगं विषण्णवृक्षं समदीदो यमुनातडीमयासी। नियमाय निमज्य वारिणि त्वाम् अभिवीक्ष्य अद त्वामभिवीक्ष्याद रथे अभि गान्धिनेयः रथेऽभि गान्धिनेया विवशः अजनि विवशोजनि किं नु इदं न्विदं विभोः ते विभोस्ते ननु चित्रं तु अवलोकनं त्ववलोकनं समन्ताद्। नियमाय निमज्य वारिणि त्वामभिवीक्ष्यादरदेवि गान्धिनेया विवशोजनि किं निदं विभोस्ते ननु चित्रं त्ववलोकनं समन्ताद्। पुनः एषा पुनरेषा निमज्य पुण्यशाली पुरुषं त्वां परमं भुजङ्गभोगे अरिकम्बुगद अम्बुजैः अरिकम्बुगदाम्बुजैः स्फुरन्तं सुरसिद्धौघपरीदम् आलुलोके सुरसिद्धौघपरीदमालुलोके। पुनरेष निमज्य पुण्यशाली पुरुषं त्वां परमं भुजङ्गभोगे अरिकम्बुगदाम्बुजैः स्फुरन्तं सुरसिद्धौघपरीदमालुलोके। सः तदा परम आत्मसौख्यसिन्तौ स तदा परमात्मसौख्यसिन्तौ विनिमग्नः प्रणुवन् प्रकारभेदैः विनिमग्नः प्रणुवन् प्रकारभेदैः अविलोक्य पुनः च पुनश्च हर्षसिन्तोः अनुवृत्त्या हर्षसिन्धोरनुवृत्त्या पुलग आवृतः पुलगावृतो ययौ त्वां स तदा परमात्मसौख्यसिन्धौ विनिमग्नः प्रणुवन् प्रकारभेदैः अविलोक्य पुनश्च हर्षसिन्धोरनुवृत्त्या पुलगावृतो ययौ त्वाम्। किमु शीतलिमा महाञ्जले यद् पुलग असौ इति यत् पुलगोऽसाविति चोदितेन तेन अधिहर्ष निरुत्तरेण सार्धं रथवासी पवन ईश पाहि मां त्वम्। किमु शीतलिमा महाञ्जले यत् पुलगोऽसाविधि चोदितेन तेन अधिहर्षनिरुत्तरेण सार्धं हृदवासी पवनेश पाहि मां त्वम्।